પધારજો। જે ભગવાનનું નામ બોલે દરેક ભગવાનનું મસ્તક ઝુકાવી વંદન કરવાનું। ओम श्रीमन महागणाधिपतये नमः। ओम इष्ट देवताभ्यो नमः। ओम कुल देवताभ्यो नमः। ओम ग्राम देवताभ्यो नमः। ओम स्थानक देवताभ्यो नमः। ओम परमेष्टि गुरुभ्यो नमः। ओम परात्पर गुरुभ्यो नमः। एतर क्रम प्रधान देवता नवकुलनाग समन्वित शाम सदाशिव वैजनाथ महारुद्राय नमो नमः। पुण्यमुन्याहं दीर्घमस्ये भ्रवन्तो भ्रवन्तो पुण्यमुन्याहं दीर्घमायुरस्तु। सुमुखश्चैकदन्तश्च कपिलो गजकर्णक लंबोदरश्रीकृतो विघ्ननाथो विनायक धूम्रकेतुर्गणाध्यक्षो भालचंद्रो गजानन द्वादशैतानि नामानि अपठे शृणुयादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटैश्चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नं वरदं ध्याये सर्वविघ्नोपशान्तये। अभिषिद्यार्थसिद्ध्यर्थं पूजितो यासुरसुरैरायणे नमोऽस्तुते। सर्वदा सर्वकार्येषु नातिदेशां मङ्गलं तेषां हृदयस्थो भगवान् मंगलाय तनोहरि। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे ते त्रिगुं स्मरामि। लाभस्तेषां जयस्तेषां कुटस्थेषां पराजय तेषामिन्दीवरसीयामो हृदयस्थो जनार्दन। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धर तत्र विजयो भूते ध्रुवानीतिर्मतिर्मम। सर्वेषारब्धकार्येषु त्रयस्त्रे भुवनेश्वर देवानुसन्दना सिद्धे ब्रह्मेशानु जनार्दन। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वर सरस्वती प्रणम यादव सर्वकार्यार्थ सिद्धये। आपने बन्ने जने बोलवानुं मम सर्व कार्य अर्थ सिद्धये सर्व कार्यार्थ सिद्धये। सर्व कार्यार्थ सिद्धये संकल्पमादाय तमारा चमची पर जमणाથી જલ પકડી રાખો તમારા હાથ તીર્દીનમ તરાવાનક્ષરમ વિષ્ણુરેવચ યોગચ્છ કरणं च वज्र विष्णुमयं जगत्। ओम विष्णोर्विष्णोर्विष्णोः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञयाः प्रमाणस्य ब्रह्मणोदितपरादिशद्वारा कल्पे वैवस्वन्वन्तरे अष्टान्तमे कलियुगे कलि प्रथम चरणे भूलोके प्रतिखण्डे जम्बूद्वीपे परशुराम समेत दण्डकारण्यदेशे मासोत्तम मासे पुण्य पवित्र मासोत्तम मासे शिवप्रिय मासे श्रावण मासे कृष्णपक्षे चतुर्थ्यामुपि पंचम्यां तीर्थोवार श्रेष्ठः सौम्यवासरानिमित्तान्नैवं ग्रहगण विशेषण विशिष्टायां शुभपुण्यतिथौ कश्यप ब्रह्मादि गोत्रोत्पन्नः। तमाરું ગોત્ર યાદ હોય તો બોલવા। ચિત્રોડિયું કઈ ચિત્રોડિયું પેલા બારોટના ચોપડે गोत्रोत्पन्नः अमरतભાઈ आत्मसुतस्य चिरंजीवी ધીરેનભાઈ નામના યજમાનस्य એ જ નામ છે ને આખું બીજું છે તો ઉપનામ અલગ હોય ને પાછું બીજું કોક અલગ બોલાતું ધીરેનભાઈ નામના યજમાનस्य સપરિવારस्य ગૌરી સમન્વિત તમારું નામ જાગૃતિબેન નામના ગૌરી સમન્વિત સપત્ની યજમાનस्य સપરિવારस्य સબાંધવस्य અખિલ કુટુંબस्य તમારા આખા પરિવારની અંદર જેટલા નામ બધાનું નામ બોલી જવાનું यजमानो सपरिवारो सबांधवस्य अखिल कुटुंबस्य बोलवानुं अहम मम आत्मना श्रुति स्मृति पुराण वेद शास्त्र उक्त पुण्य फल प्राप्ति अर्थम आदि व्याधि उपाधि निवारण अर्थम सर्वत्र धंधा उद्योगी यश विजय लाभादि प्राप्ति अर्थम अप्राप्त लक्ष्मी प्राप्ति चिरकाल संरक्षण सकल मन कामना संसिद्धि अर्थम लोके सभायां राजद्वारे सर्वत्र मनोरथ कार्य सिद्धि अर्थे